सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन गुरुः उत्तमतया भक्तानां मार्गदर्शनं करोति स्म। भक्तेषु एकैकस्य एकैका समस्या। कश्चन वदति मया उद्योगात् च्युतिः प्राप्ता इति। अपरः वदति सुहृदः मां दूरीकृतवन्तः इति। इतरः वदति मम सम्पत्तिः समग्रतया नष्टा इति। अन्यः वदति मम पत्नी मां परित्यज्य गता इति। गुरुः तु एकैकस्यापि कथनं विस्तरेण श्रुत्वा भवान् तु पुण्यवान् इति उक्त्वा तेन किं करणीयम् इति उपदिश्य प्रेषयति। एकस्मिन् दिने कश्चन भक्तः आश्रमम् आगत्य महात्मन् भवतः अनुग्रहेण अहं सन्तोषेण अस्मि इति अवदत्। तच्छ्रुत्वा गुरुः तं बलात् कपोले प्राहरत्। ततः गुरुभक्तयोः मध्ये किमपि सम्भाषणं प्रावर्तत। नूतनः कश्चन शिष्यः एतद् दृष्ट्वा ज्येष्ठं शिष्यम् अपृच्छत्, आर्या, अस्माकम् आचार्यस्य आचरणस्य आन्तर्यमेव मया न अवगम्यते। दुःखे विद्यमानं सः वदति भवान् पुण्यवान् इति। सन्तोषेण स्थितवन्तं तु सः प्रहरति, एवं किमर्थम् इति। तदा ज्येष्ठः शिष्यः अवदत्, यः दुःखे भवेत् सः आत्मना कृतं दोषम् अवगच्छति, आध्यात्ममार्गे अग्रे गच्छति च। अतः दुःखे स्थितं जनं भवान् भाग्यवान् इति उक्त्वा गुरुवर्यः तदीयं दोषमपि ज्ञापयित्वा आध्यात्ममार्गेण कथं गन्तव्यम् इति उपदिशति। यः सन्तोषेण स्थितः अस्मि इति अवदत् सः भ्रान्तिमार्गे आसीत्। स्वस्य दोषः कः इति सः न जानाति स्म, ज्ञातुं प्रयासमपि न करोति स्म। अतः एव गुरुः तं कपोले प्रहृत्य तदीयं दौर्बल्यम् अज्ञापयत्। ततः तदीयान् लोपान् अपि ज्ञापयित्वा तेन आत्मपरिष्काराय किं किं करणीयम् इति तेन बोधितं। भवान् तु आचार्यस्य प्रथमप्रतिस्पन्दमात्रं दृष्टवान्। तदीयेषु अग्रिमेषु प्रयासेषु अवधानं न दत्तवान् एव। किं कृतं चेत् कः आध्यात्ममार्गे अग्रे गच्छेत् इति गुरुवर्यः सम्यक् जानाति, तदनुगुणमेव व्यवहरति सः इति।